ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ మాత్రే నమ శ్రీ సుబ్రహ్మణ్యాష్టకం ఈ అష్టకం పఠించడం లేదా భక్తితో వినడం వలన సత్సంతానం కలుగుతుంది సర్వ రోగాల నుండి కాపాడుతుంది కోటి జన్మల పాపాలను ఈ సుబ్రహ్మణ్యాష్టకము తక్షణమే పారద్రోలుతుంది మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ సుబ్రహ్మణ్యాష్ట స్వామినాథ కరుణాకర దీనబంతో श्रीपार्वतीसुमुखपङ्कजपद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा वल्लीशनाथमम देवादि करावलम्बम् देवादिदेवनुतदेवगणाधिनाथ देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपादा देवर्षि नारदमुनीन्द्रसुगीतकीर्ते मम देहि करावलम्बम् नित्यान्नदाननिरताखिलरोगहारिन् तस्मात् प्रदानपरिपूरितभक्तकामा श्रुत्यागमप्रणववाच्य निजस्वरूपा वल्लीशनाथमम देहि करावलम्बम् क्रौञ्चामरेन्द्रमदखण्डनशक्तिशूला पाशादिशस्त्रपरिमण्डितदिव्यपाणि श्रीकुण्डलीशधृततुण्डसिखीन्द्रवाहा मम देहि करावलम्बम् देवाधिदेवरथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तं शूरं निहत्य सुरकोटिभिरिड्यमाना वल्लीशनाथ मम देहि करावलम्बम् हारादिरत्नमनियुक्तकिरीटहार केयूरकुण्डलसत्कवचाभिरामा हे वीरतारकजयामरबृन्दवन्द्या वल्लीशनाथ मम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुतेन्द्रिमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाथ वल्लीशनाथ मम देहि करावलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं चिक्त्वा तु मामवकलाधरकान्तकान्त्या वल्लीशनाथमम देहि करावलम्बम् सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमायन्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्योऽष्टकमिदं प्रातरुद्धाय यत् प्रटेत् पापं तत्क्षणादेव नश्यति इति सुब्रह्मण्याष्टकं यदक्षरपदभ्रष्टं मात्रा हीनं यद्भवेत् तत्सर्वं क्षम्यतां देवा प्रसीद परमेश्वरा सर्वं श्रीशिवार्पणमस्ति